Nirmal is 9 years old and currently studying in Fernvale Primary School in Singapore. She has been showing keen interest in Bhagavad Gita since the age of 5 and has been participating in Gita Jayanti Singapore competitions every year since 2021. Over to you, Mahati. Start. One second. Also, she is memorized up to verse 20. After that, from verse 21, Satish will take over. Yeah, Satish, be on standby so that you can take over. After you can have a short few seconds gap, doesn't matter, but you can take over. Are you? Hare Krishna. Start. Mm. You can start. Mm. Start, Jana. Hare Krishna. Hare Krishna. Om Shri Paramatma. ॐ श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेर्जन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्वध्वम् एष वो स्विष्टकामधुक् देवान् भावयता देव ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तेरत्तान् प्रदायेभ्यः यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्सः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मात् तस्मात् असक्तः सततं कार्यं तस् कर्म
तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि हरि ओम् यद्यद् आचरति श्रेष्ठस्तद्देवातरो जनाः यत् परमानं कुरुते लोकस्तद् अनुवर्तते न मे परतांसि कर्तव्यं त्रिषु लोकेषु किञ्चन नानाप्तम् अवाप्तव्यं वर्तयेव च कर्मणि यदिहं न वर्त्येयं चातुकर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उच्येते इमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च न कर्तास्यम् उपहन्यामि मा प्रजाः शक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा शक्तश्चिरुक्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मामतम् इदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न संयन्तो मुच्यन्तेऽपि कर्मभिः एतत् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांश्च विनष्टान् चेतसः सदृशं चेतसे स्वस्याः प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवसमागच्छेत् तौ अस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलातीव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महासानो महापाप्मा विद्धेयेनं वैरिणम् धूमेनाव्रियते वह्ने यथादर्शो मलेन च यतो लेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धि अस्याधिष्ठानमुच्यते एतैर्विमूयते स ज्ञानम् आवृत्य देहिनां तस्मात् त्वम् इन्द्रियाणादौ नियम्य भरतर्षभ पापमानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संशयात्मानमात्मनां जहि शत्रुं महाबाहो कामरूपं दुराशदम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। कृष्णार्पणमस्तु। Hari Om. Satish, I will introduce you. Just wait. Okay, thank you very much, Mahiti. You can hear me, Mahiti?
what do you like in the chapter 3? Why do you like Bhagavad Gita, and what do you like in chapter 3? Why do you like Chapu? Why do you like Bhagavad Gita? What do you like in Bhagavad Gita? What do you like in chapter 3? You can answer as you like. Chapu. I like it. Krishna ji educates. It is pleasing Krishna. Chapu, no, you say. She's a little bit shy, Shiva. I put her on spotlight. No problem. Telugulo చెప్పు. Telugulo No, చెప్పు. she's better in English. Okay. Yeah. Okay, it's okay. No problem. Hari Om. Thanks, Nirma. Okay. So we are now chapter 4. Okay. I think speed wise is okay, it looks like. Only thing, Satish and Vidya was little bit fast for us, you know. So maybe little bit you can slow down if you don't mind. Okay. So let me introduce Satish, and of course Vidya will also chant subsequently. I'm just going to record you. Okay.